ॐ सकल सौभाग्यदायक श्री विष्णु सहस्रनाम स्तोत्रम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य धीरदभक्त्रादः पारिषदः परः सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तिः पौत्रमकल्मषं पराशरत्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभो विष्णवे ओम नमो विष्णवे प्रभो विष्णवे ओम नमो विष्णवे प्रभो विष्णवे ओम नमो विष्णवे प्रभो विष्णवे श्रीवैशम्पायनोवाच श्रुत्वा धर्मानुशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवावभाषत युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तु कं कमर्चन्तः प्राप्नुर्मानवः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् भीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः शततिष्ठतः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यानं स्तुवन्नमश्चंश्च जयमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्णं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतो भवद्भवम् एष मे सर्वधर्माणां धर्मधिको तमो मतः यद्भक्ता पुण्डरीकाक्षं स्तवैरच्यन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां जो वयः पिता यतः सर्वाणि भूतानि भवन्त्यदि युगागमे यस्मिंश्च प्रलयमयान्ति पुनरेवो युगक्षये तस्य लोको प्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापो भयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसमाहृदयं तस्य शान्त्यर्थे विनियोज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अथ पूर्वन्यासः श्रीवेदव्यासोवाच ओम अस श्रीविष्णुर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्री वेदव्यास भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरीति बीजं देवकीनन्दनः स्रष्टेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खभिन्नन्दकी चक्रीति कीलकं शारं धन्नागदाधर इत्यस्त्रं रथाङ्गपाणिरक्षभ इति नेत्रं त्रिसमासामघः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः कालो इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामस्तोत्रपाठे विनियोगः अतो नासः ओम शिरसि वेदव्यास ऋषये नमः मुखे अनुष्टुप् छन्दसे नमः हृदि श्रीकृष्ण परमात्म देवतायै नमः गुह्ये अमृतांशुद्भवो भानुरीति बीजाय नमः पादयोर्देवकीनन्दनः षष्ठेति शक्तये नमः सर्वाङ्गे शङ्खभिन्नन्दकी चक्रिति कीलकाय नमः करसङ्कुटे मम श्रीकृष्णप्रीत्यर्थे जपे विनियोगाय नमः।
अथ विषादिनाशः करन्नाशः ओम विष्णु विष्णुवषट्कार इत्तंगुष्टाभ्यां नमः अमृतांशुद्भवो भानुरीति तर्जनीभ्यां नमः ब्रह्मण ब्रह्मविद् ब्रह्मेति मध्यमाभ्यां नमः सुवर्णबिन्दुरक्षभ इत्तनामिकाभ्यां नमः निमीषनिमीसहस्रग्वीति कनिष्ठिकाभ्यां नमः रथांगपाणिरक्षभ इति करतलकरपृष्ठाभ्यां नमः अध षडङ्गनाशः ओम विश्वं विष्णुर्वषट्कार इति हृदयाय नमः अमृतांशुद्भवो भानुरीति शिरसे स्वाहा ब्रह्मणो ब्रह्मविद् ब्रह्मेति शिखायै वषट् सुवर्णबिन्दुरक्षभ इति कवचाय हुं निमिषनिमिषसद्भृति नेत्रत्रयायो बहुषट् रथांगपाणिरक्षभ इत्यस्त्राय फट् श्रीकृष्ण प्रीत्यर्थे विष्णु दिव्य सहस्रनाम जपमहं करिष्ये इति संकल्पः ध्यानम् क्षीरदन्वत प्रदेशे शुचिमणि विलसत सैकतैर्मौक्तिकानां मालाक्लप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तो पीयूषवर्षैः आनन्दिनः पुनीयाद लीनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियत्सुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावशाः शिरो दौर्मुखमपि दहनो यस्य वास्तेवमुग्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगी गन्धर्वदैत्यैः चित्रं रं रमते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ओम नमो भगवते वासुदेवाय। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सङ्कं कौस्तवोद्भासितांगं पुण्यपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तवश्रियं नमामि विष्णुं शिरसा चतुर्भुजं छायायां परिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायुताक्षमलं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्तभ्यामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। ॐ विश्वस्मै नमः। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यो भवत्प्रभुः भूतकृद्भूतविद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञक्षर एव च योगयोगो विदां नेता प्रधानो पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थानुर्भूतादीनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवो प्रभुरीश्वरः शम्भुरादित्यो पुष्कराक्षो महासनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशो पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वाष्टा सविष्टस्थविरध्रुवः आग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रौतस्त्रिकुब्धां पवित्रं मङ्गलं परम् ईशानः प्राणतः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भभूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मो विश्वरेतः प्रजाभवः अह संवत्सरो बैलः प्रत्ययः सर्वदर्शनाः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकवीरमे आत्मा सर्वयोगो विनिश्रितः वसुर्वसु मनः सत्तः सन्मतः संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवः
अमृत शतस्थानुर्वरारोहो महातपा सर्वगः सर्वविद्भानुर्विचक्षेनो जनार्दनः वेद वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्भुवश्चतुर्दंष्टो चतुर्भुजः भ्राजिष्णुर्भजनं भोक्ता सहिष्णुर्जगदादिजः अनोघो विजयो येता विश्वयोनिः पुनर्वसु उपेन्द्रो वा मनः प्रांशु रमोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गोऽधीतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुतिः अनिर्देशो बभूषिमान् नमयात्मा महाद्रिजी महेशासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविताम्पतिः मरीचिर्दमन हंसो सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्यु सर्वदिक्सिंह सन्धता सन्निमा स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरु तमो धामो सत्तः सत्ता पराक्रमः निमिषो निमिषहस्रग्भि वाचस्पतिरुदारधिः अग्रणी ग्रामणिः श्रीमान् न्यायनेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतो संक्रमर्दनः अहस्संवर्तको मणिर्नीलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदिग्विश्वभुविभुः सत्कर्ता सत्कृतः साधुर्जनुः नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट शिष्टगिच्छुचि सिद्धार्थो सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा विशोधरः वर्धनो वर्धमानश्चो विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपो शिपिविष्ठो प्रकाशनः ओजस्तेजोदुतिधरः प्रकाशात्मा प्रतापनः रिद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशु भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मो पराक्रमः भूतभव्यो भवन्नाथो पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् ईष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधगित्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणो प्राणदो वासुवानुजः अपामनिधिरधिष्ठानः प्रमत्तः प्रतिष्ठितः स्कंधः स्कंधधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलो शतावर्तो पद्मिपद्मो निवेक्षणः पद्मनाभोरविन्दाक्षो पद्मगर्भो शरीरहृत् महर्तिरिद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलशरवो भीमः समयोगो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवांशमितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरो सह महीधरो महाभागो वेगवानो मितासनः उद्भवक्षोभनो देव श्रीगर्भो परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानो संस्थान स्तनदो ध्रुवः परर्धि परम स्पष्ट तुष्ट स्पुष्ट सुवेक्षणः राम विराम विरजो मार्गनेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्म धर्मो विदुत्तमः वैकुंठो पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्यक्तवायुरधक्षजः ऋतुसुदर्शनः कालो परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः सविष्टो धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रिक्षमक्षामः समीहनः यज्ञयुज्यो महेज्यश्चो क्रोतुः सत्रं शतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मो सुघसो सुखदः श्रुहित् मनोहरो जितक्रोधो वीरबाहु विदारणः शापनः शवसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मी
षट्शरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गावस्तिनेमि सत्त्वस्तसिंहभूतो महेश्वरः आदिदेवो महादेवो देवसोदो हृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरो भूतभुद्भोक्ता गोविन्द्रो भूरिदक्षिणः सोमपौमृतपः सोमपुरजित् पुरुषोत्तमः विनयजयो सत्यसन्धो दासार्हो सतताम्पति युवो विनोयिता साक्षी मुकुन्दो मितविक्रमः अम्मो निधिरनन्तात्मा महादधिशयन्तकः अजो महारोषा भावो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दो सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यो कृतज्ञो मेदिनीपति द्विपदस्त्रीदशाध्यक्षो महाशृङ्गो कृतान्तकृत् महावराहो गोविंदो सुसेनो कनकांगदी गुह्यो गवीरगहनो गुप्तश्चक्रो गदाधरः वेदासांगो जितः कृष्णो दृढः संकर्षणच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यो सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो दविनप्रदः देवस्पृक् सर्वदिग्व्यासो वाचस्पतिर्योनिजः त्रिसमासामघः साम निर्वाणं भेषजं विशाख समन्नासपृच्छमः शान्तनिष्ठा शान्तिपरायणां शुभाङ्गो शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता विषवाक्षो विषप्रियः अनिर्वर्तिनी वृतात्मा क्षक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवास श्रीपति श्रीमतांबरः श्रीदा श्रीशा श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरः श्रेयो श्रीमन्लोकोत्रयाश्रयः साक्षः संगो सतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षुर्निशो शश्वतस्थिरः भूषयो भूषणो भूतिर्भीषकः शोकनाशनः अर्चिस्मानो चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मीतविक्रमः कालनेमि निहावीरो शौरिशूरो यनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपाल कामिकान्तः कृतागमः अनिर्देश्यो वपुर्विष्णु धीरनन्त धनञ्जयः ब्रह्मणो ब्रह्मकिद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञ ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगा महाक्रोतुर्महायज्ञा महायज्ञो महाहवि स्तवः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्ण पुरोहिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदो वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्बुद्धि सत्परायणः शूरसेनो ययुश्रेष्ठो सन्निवासो शिवामुनः भूतवासो वासुदेवो सर्वासु निलयो नलः दर्पः दर्पदो दीप्ता दुर्धरो थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमुक्तिरव्यक्तः शतमूर्तिः शताननः एकनैकशवक्कः किं जदत्त पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्ण हेमांगो वरांगश्चंदनांगदी वीरः विषमः शून्नो भीतशीरो चलश्चलः अमानी मानदो मन्न लोकस्वामी त्रिलोकधिक सुमेधा मेतजो धन्न सत्यमेधा धराधरा तेजवृषदुतिधर सर्वशास्त्रो भृतांबर पग्रहो निग्रहो व्याघ्रो नैकसिंहो कदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्भुवश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्भेदो विवेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगलोकसारंगो सुतंतुस्तंतुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भावक सुंदरः सुंदरत्ननाभो सुलोचनः अर्कवाजसनशृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षभ्यो सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशुस्मृतो वपु सर्वज्ञ सर्वतोमुखः सुलभ सुव्रतः सिद्ध शत्रुजिच्छत्रुतापनः नैग्रथो दुम्बरम् अश्वत् श्चानुरान्ध्रो निषूदनः सहस्रार्ची सप्तजिह्वो सप्तविधा सप्तवाहनः अमूर्तिरो
नगोचिन्तो भयकृत् भयनाशनः अनुर्बृहत्कृशस्थूलो गुणभिर्निर्गुणो महान् अधृतः सधृतः स्वासो प्राग्वंशो वंशवर्धनः भारवृत्कथितो योगी योगीशो सर्वकामदः आश्रमश्रमणः श्यामः सुपन्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डदमोयितादमः अपराजित सर्वसौ नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्तो सत्त्वधर्मो परायणः अभिप्रायः प्रियार्हो प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योति सुरुचिर्हुतु विभुः रविर्विरोचनः सूर्यो सवितारो विलोचनः अनन्तो हुतभुद्भोक्ता सुखदो नैकजग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनो कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकित् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणा आरुद्रः कुण्डली चक्री वृक्कमूर्जितशासनः शब्दातिगो शब्दसः शिशिर शर्वरीकरो अक्रूरः पेशालो दक्ष दक्षिणः शमिनाम्बरो विद्युत्तमो वितो भयो पुण्यश्रवणकीर्तन उत्तरनो दुष्कृतिः पुण्यदुःस्वप्ननाशन वीरः रक्षणो वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तश्रीर्जितमन्नुर्भयापः चतुरस्यैकवीरात्मा विदिशो वैदिशो दिशः अनादिर्भुर्भुवल्लक्ष्मी सुवीरो रुचिराङ्गदी जनो नो जन्म जन्मादिर्भीम भीमो पराक्रमः आधारो निलय धाता पुष्पः स प्रजागरः उद्धगः सत्पथाचारो प्राणदः प्रणभो पनः प्रमाणं प्राणनिलय प्राणभित् प्राणजीवनः तत्त्वं तत्त्वो विवेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्सस्तरुस्तारो सविता प्रपितामहः यज्ञ यज्ञपतिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुः यज्ञसाधनः यज्ञान्तकी यज्ञगुह्यो मन्नमन्नाद एव च आत्मजोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्खभिर्नन्दकी चक्री शारं धन्ना गदाधर रथाङ्गपाणि रक्षभ सर्वप्रहरणायुधो सर्वप्रहरणायुधो नमो सर्वप्रहरणायुधो नमो सर्वप्रहरणायुधो नमो वनमाली गदी शारंगी शंखी चक्री चनंदकी श्रीमान्नारायणर्विष्णु वासुदेवोभिरक्षतु श्री वासुदेवोभिरक्षतु ओम नमो श्री वासुदेवोभिरक्षतु ओम नमो श्री वासुदेवोभिरक्षतु ओम नमो भीष्मोवाच इतिदं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यानां शेषेण प्रकृतिरितं य इदं शृण्वान् नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सौमुत्र्यः च मानवः वेदान्तो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यधनसमृद्धः सच्छूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी च अर्थमाप्नुयात् कामानुवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमाञ्जो सदत्तायो शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत् यशो प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयो प्राप्नोत्तमम् न भयं क्वचिदाप्नोपि वीर्यं तेजश्च विन्दति भवत्तरोगद्युतिमान् बलरूपो गुणान्वितः रोगार्तमुच्यते रोगात् बद्धमुच्यते बन्धनात् भयान्मुच्यते भीतस्तु मुच्यतापन्नो आपदः दुर्गन्नति तरत्याशु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयोमर्तो वासुदेवो परायणः सर्वपापो विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवो भक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधि भयं नैव उपजायते इमं स्तवमुदीयानः श्रद्धा भक्तिसमन्वितः उच्यतात्मसुखशान्ति श्रीहृतिस्मृतिकीर्तिभिः न क्रोधना मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमं दौः सचन्दनक्षत्रखं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मना ससुरासुरो गन्धर्वं सहस्रो राक्षसं जगद्वशे वर्ततेदं कृष्णस्य च चराचरं ससुरासुरगन्धर्वं
सयक्षरनाराक्षसं जगद्वशे वर्ततेदं कृष्णस्य च चराचरम् इन्द्रियाणि मनोबुद्धि सत्तं तेजो बलं धृति वासुदेवात्मकन्नाहं क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचारो प्रभवो धर्मो धर्मस्य पौरच्युतः ऋषयो पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवं योगज्ञानं तथा शङ्खं विद्या शिल्पादिकर्म च वेदः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतम् एतद्भूतान्यनेकशः त्रिलोक्यं वैभवभूतात्मा भुङ्क्ते विश्वभुगव्यः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यो इच्छेत्पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरो भजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ नमो न ते यान्ति पराभवम् ॐ नमो न ते यान्ति पराभवम् ॐ नमो अर्जुन उवाच पद्मपत्रो विशालाक्षो पद्मनाभो सुरोत्तमः भक्तानामनुरक्तानां त्राता भवो जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवाः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः स्तुत एव न संशय ॐ नमः स्तुत एव न संशय ॐ नमः व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतो निवासोऽसि वासुदेवो नमस्तुते श्रीवासुदेव नमस्तुते ॐ नमः श्रीवासुदेव नमस्तुते ॐ नमः श्रीवासुदेव नमस्तुते ॐ नमः पार्वत्युवाच केन पायेन लघुना विष्णुर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छामहं प्रभो ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानन ॐ नमो राम नाम वरानन ॐ नमो राम नाम वरानन ॐ नमो ब्रह्मोवाच नमस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिररूपाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ॐ नमः सहस्रकोटियुगधारिणे नमः ॐ नमः सहस्रकोटियुगधारिणे नमः ॐ नमः संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयर्भूति ध्रुवाणी तिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्तः विषण्णाः शिखिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकृत्य नारायणशब्दमात्रं विमुक्तो दुःखाः सुखिनः भवन्तु ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमो महिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनः भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोभयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदः शतं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णम् नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्तो वासुदेवो नमस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेवो नमस्कारः केशवं प्रति गच्छति एष निष्कटनः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दो रहितागमं
सर्ववेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनं यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेकलं वा क्रूरं सर्वं व्यपहति दह्यन्ते रिपवस्तस्य सोमः सर्वे सदाग्रहा विलीयन्ते च पापानि स्तवे हास्मिन् प्रकीर्तिते येन ध्यातो श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदातानि शूराः सर्वे समर्चिताः यो लोके परे व्यापी न भयं विद्यते क्वचित् नाम्नां सहस्रं जोधीते द्वादशं मम सन्निधौ शनैर्दहन्ति पापानि कल्पकोटिशतानि च असत्थ सन्निधौ पार्थो दैत्या मनसि केशवम् पठेन्नाम सहस्रं तु गवं कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनो संस्थितः नरो मुक्ति भवाप्नोति चक्रपाणिर्वचो तथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चन्न पापस्य का कथा सर्वपापो विनिर्मुक्तो विष्णुलोकं स गच्छति ओम आपदामपहर्तारं दातारं सर्वसंपदं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तानं भीतानां भीतिनाशनं दिशतां कालदण्डं तं रामचन्द्रं नमाम्यहं नमः कोदण्डहस्ताय सन्धिकृतशराय च खण्डिताखिलदैत्याय रामाय पन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः अग्रतपृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपुण्यधन्नान्नौ रक्षतां रामलक्ष्मणौ सन्नद्धो कवची खड्गी चापबाणो धरो युवा गच्छन् ममाग्रतो नित्यं रामः पातु सलक्षणः अच्युतानन्द गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगं सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यमुद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परं नास्ति न देवं केशवात् परं शरीरे जर्झरीभूते वैदिकस्तो कलेबरे औषधं जाह्नवीतोऽयं वैद्यनारायणो हरि आलढ्य सर्वशस्त्राणि विचार्यो च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरि यदक्षरो पदभ्रष्टं मात्रहीनं च यद्भवेत् तत्सर्वं सम्मतां देवो नारायणो नमस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च नुन्नानि चातिरिक्तानि क्षमस्व पुरुषोत्तमं हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्।